सुखिनः सर्वे। सुभद्रा शेखरयोः एकमात्रपुत्री आसीत् ऊर्मिळा। एका एव पुत्री इति कारणेन अत्यन्तं प्रीत्या एव तां पालितवन्तौ तौ। ऊर्मिळा अपि मातापितरौ विहाय कदापि न तिष्ठति स्म। यदा ऊर्मिळा प्राप्तवयस्का अभवत् तदा शेखरः वरान्वेषणम् आरब्धवान्। जामाता स्वगृहे एव वसेत् इति सुभद्रायाः तु अपेक्षा। यद्यपि शेखरः अपि तथैव इच्छति स्म, तथापि तेन अन्विष्टेषु वरेषु कोऽपि श्वशुरगृहे वासं कर्तुं न इष्टवान्। अन्ते सुभद्रा शेखरौ निर्णीतवन्तौ यत् पुत्रीं पतिगृहम् एव प्रेषयिष्यामः इति। ततः पार्श्वग्रामस्थः राजेशः नाम युवकः ऊर्मिळायाः परिणयम् अङ्गीकृतवान्। गृहद्वयस्यापि ज्येष्ठाः मिलित्वा सम्भाषणं कृतवन्तः। ऊर्मिळा राजेशयोः विवाहः वैभवेन सम्पन्नः च। ऊर्मिळा पत्या सह तस्य गृहं गतवती अपि। मातृगृहे बहुलालनेन पोषिता इति कारणेन ऊर्मिळा पतिगृहे समञ्जनपूर्वकं जीवने कष्टम् अनुभूतवती। 15 दिनेषु अतीतेषु एव सा मातृगृहं गच्छामि इति कथनम् आरब्धवती। न केवलं तावत्, मया सह आगत्य मम मातृगृहे एव वसतु इति पतिं सानुरोधं पुनः पुनः उक्तवती च। राजेशः तत् सर्वथा न अङ्गीकृतवान्। पतिगृहे वासं कर्तुम् अशक्ता ऊर्मिळा एकस्मिन् दिने मातृगृहं प्रत्यागतवती एव। तस्याः आगमनेन सुभद्रा शेखरौ सन्तुष्टौ। पुत्र्याः पतिगृहगमनेन तौ अपि वियोगदुःखम् अनुभवतः स्म। मातृगृहं प्रति आगमनानन्तरं सप्ताहाभ्यन्तरे पतिः द्रष्टव्यः इति इच्छा अभवत् ऊर्मिळायाः। मातापित्रोः सान्त्वनवचनानि अपि अशृण्वती सा पतिगृहं गमिष्यामि एव इति दृढस्वरेण उक्तवती। या विवाहात् पूर्वम् एकं दिनमपि मातापित्रोः वियोगं न सहते स्म, तां श्वशुरगृहे एव वसामि इति वदन्तीं पुत्रीं दृष्ट्वा सुभद्रा आश्चर्यचकिता अभवत्। एकस्मिन् दिने प्रातः एकाकिनी पतिगृहं प्रति प्रस्थितवती एव ऊर्मिळा। तस्मिन् एव समये तस्याः पतिः राजेशः अपि पत्न्याः विरहम् असहमानः ऊर्मिळां द्रष्टुं गन्तव्यम् इति निश्चितवान्। भवान् एव पत्न्याः गृहं गच्छति चेत् गौरवस्य हानिः भविष्यति, अतः मा गच्छतु इति तस्य मातापितरौ अपि बहु बोधितवन्तौ। भवान् भूस्वामिनः पुत्रः, तादृशः भवान् तत्र पत्न्याः गृहे वासेन अस्माकं वंशस्य प्रतिष्ठां धूलिसात् करोति किम् इति कोपेन पृष्टवान् राजेशस्य पिता। अहं किमपि वक्तुं न इच्छामि तद्विषये, किन्तु अहं गच्छामि एव इति उक्त्वा राजेशः गृहात् प्रस्थितवान् एव। मार्गे ऊर्मिळा राजेशौ परस्परं मिलितवन्तौ। अकस्मात् परस्परं दृष्ट्वा तौ सन्तोषेण मूकौ जातौ। ऊर्मिळा कथमपि समस्थितिं प्राप्य प्रथमं पतिम् उक्तवती, अहं भवतः गृहे उषितुं न इच्छामि। पत्न्याः गृहे वासं लज्जास्पदं मन्यते भवान्, अतः इदानीं किं करवाम इति। राजेशः किञ्चित् चिन्तयित्वा उक्तवान्, अन्ते अवशिष्टः तु एकः एव मार्गः। उभयोः गृहे अपि वासः मास्तु। पृथक् गृहं निर्माय आवां स्वकीये गृहे एव वसाव। तदा तदा गृहद्वयमपि गत्वा तैः मिलित्वा आगच्छाव। विवादेन विना सुखेन जीवनमेव प्रधानम्
इति। ऊर्मिला सन्तोषेण अङ्गीकृतवती। प्रवृत्तं सर्वं ज्ञात्वा राजेशस्य पिता पत्नी, पश्यतु, मम पुत्रः वंशस्य गौरवं रक्षितवान्, पत्न्याः गृहे तु वासं न कृतवान्, यतः सः मम एव पुत्रः खलु। मम पुत्री श्वशुरगृहं नागतवती, जामातरमेव स्वमार्गे आनीतवती अस्ति। सा मम पुत्री खलु इति सानन्दम् उक्तवती सुभद्रा। एवं सर्वं शुभकरम् अभवत्। कथा समाप्ता।